ये आकाशवाणी दिल्ली है। लीजिए सुनिए माननीय प्रधानमंत्री श्री नरेंद्र मोदी के मन की बात का संस्कृत अनुवाद। मम प्रियाः देशवासिनः, नमस्कारः। मन की बात इत्याख्ये कार्यक्रमे भवतां समेषां स्वागतम्। अशेषे हि देशे सम्प्रति पर्वणाम् उल्लासः प्रसृतः अस्ति। अस्माभिः कतिपयदिनेभ्यः पूर्वं दीपावलीपर्व समाचरितम्। अथ च अधुना बहुसंख्याकाः जनाः सूर्यषष्ठीपूजायां व्यस्ताः सन्ति। गृहेषु ठेकुआ इत्याख्यः भोज्यपदार्थः निर्मीयमाणः, यथास्थलं घट्टाः अलङ्क्रियमाणाः, आपणकेषु चाकचिक्यं च दृश्यमानम्। सर्वत्र श्रद्धायाः स्वत्वस्य परम्परायाश्च सङ्गमः अवलोक्यते। सूर्यषष्ठी व्रतपालन तत्पराः महिलाः येन समर्पणेन यया निष्ठया च एतत् पर्व उद्दिश्य सज्जतां कुर्वन्ति तत्सर्वं निश्चयेन बहुप्रेरणादायकं वर्तते। सखायः, सूर्यषष्ठी महापर्व नूनं संस्कृति प्रकृति समाज सम्बद्धायाः गहनैकतायाः प्रतिबिम्बस्वरूपम्। समाजस्य प्रत्येकं वर्गः सूर्यषष्ठी सम्बद्धेषु घट्टेषु एकत्र स्थितः भवति। दृश्यमेतत् भारतस्य सामाजिकैकतायाः सुन्दरतमम् उदाहरणमस्ति। देशे विश्वे वा भवद्भ्यः यत्र यत्र अपि अवसरः प्राप्येत तदा सूर्यषष्ठी पर्वणि अवश्यं सम्मिलिताः भवन्तु। स्वयमपि अद्वितीयम् अनुभवं साक्षात् कुर्वन्तु। अहं षष्ठी मातरं नमामि। सर्वेभ्यः देशवासिभ्यः सविशेषं बिहार झारखंड पूर्वाञ्चलस्थेभ्यः जनेभ्यः सूर्यषष्ठी महापर्वणः शुभकामनां प्रयच्छामि। सखायः, पर्वणाम् एतस्मिन् अवसरे मया भवतः आलक्ष्य पत्रमेकं लिखित्वा स्वभावनाः संविभाजिता आसन्। मया तस्मिन् पत्रे देशस्य तासाम् उपलब्धीनाम् उल्लेखः कृतः आसीत्, याभिः पर्वणां चाकचिक्यं पूर्वतः अपि अधिकं जातम्। एतस्य पत्रस्य प्रतिक्रियारूपेण मदर्थं देशस्य अनेक नागरिकाः स्वस्वसन्देशान् प्रेषितवन्तः सन्ति। निश्चयेन ऑपरेशन सिन्दूर इत्येतत् विशेषाभियानं प्रत्येकं भारतीयं गौरवेण पूरितवदस्ति। एतस्मिन् क्रमे तेषु अपि क्षेत्रेषु आनन्ददीपाः प्रज्वलिताः, यत्र माओवादगतस्य आतङ्कस्य अन्धकारः आवृतः भवति स्म। जनाः तस्य माओवादगतस्य आतङ्कस्य मूलतः नाशमिच्छन्ति, येन तदीय बालानां भविष्यं सङ्कटग्रस्तं विहितमासीत्। वस्तु सेवाकर संग्रहोत्सवमभिलक्ष्य अपि जनेषु अतीव उत्साहः अस्ति। एतत् क्रमे अस्मिन् वर्षे पर्वसु अन्यदपि सुखदं किञ्चिदवलोकितं गतम्। आपणकेषु स्वदेशनिर्मितवस्तूनां क्रयणं सविशेषं वर्धितमस्ति। मदर्थं प्रेषितेषु सन्देशेषु जनाः सूचितवन्तः यत् ते एतस्मिन् क्रमे कान् स्वदेशनिर्मितान् उत्पादान् क्रीतवन्तः इति। सखायः, स्वपत्रे मया खाद्यतैलस्य प्रयोगे प्रतिशतं 10 नैयून्यम् अपि प्रार्थितमासीत्। एतस्मिन् विषये अपि जनाः अतीव सकारात्मकभावं प्रदर्शितवन्तः। सखायः, स्वच्छतायाः स्वच्छता प्रयत्नस्य च विषये अपि असंख्य सन्देशाः मया प्राप्ताः। अहं देशस्य पृथक् पृथक् नगराणां प्रेरणाप्रदाः गाथाः संविभाजयितुम् इच्छामि। छत्तीसगढ़ राज्यस्य अंबिकापुरे प्लास्टिक इत्येतस्य अपशिष्टस्य स्वच्छतायै एकः अद्वितीयः उपक्रमः समारब्धः अस्ति। अंबिकापुरे गार्बेज कैफे इत्येतेषाम् अवकरगृहाणां प्रचालनं जायमानमस्ति। एतेषु अवकरगृहेषु प्लास्टिक इत्येतस्य अपशिष्टं प्रापय्य पूर्णभोजनं कार्यते। यदि कश्चन 1 किलोग्राम परिमितं प्लास्टिक इति आनयति तर्हि असौ मध्याह्नभोजनं रात्रिभोजनं वा प्राप्नोति। यः च अर्ध किलोग्राम परिमितमेव प्लास्टिक इति आनयति तर्हि असौ प्रातराशमवाप्नोति। एतानि कैफे इत्याख्यानि अवकरगृहाणि अंबिकापुरनगर निगमेन सञ्चाल्यमानानि सन्ति। सखायः, एवं विधमेव उत्कृष्टं बेंगलुरु नगरस्य अभियन्ता कपिल शर्मा अपि कृतवान् अस्ति। बेंगलुरु नगरं सरोवराणां नगरम् इति कथ्यते। अत्रत्यानां सरोवराणां नवजीवनप्रदानपरम् अभियानं कपिलवर्येण अस्ति आरब्धम्। कपिलवर्यस्य दलेन
बेंगलुरु नगरे समीपवर्ति क्षेत्रेषु च 40 कूपाः 6 च सरोवराः पुनरपि समुद्रिताः सन्ति। विशेष तथ्यं तु एतत् यत् तेन स्वीये अभियाने निगम संस्थाः स्थानीय जनाश्च सम्मिलिताः सन्ति। तदीया संस्था पादपारोपणाभियाने अपि संलग्ना। सखायः अंबिकापुर बेंगलुरु इत्येतैः सम्बद्धानि प्रेरणाप्रदानि उदाहरणानि ज्ञापयन्ति यत् यदा दृढनिश्चयः भवति तदा परिवर्तनस्य आगमनमपि अनिवार्यतः भवत्येव इति। सखायः परिवर्तनपरस्य प्रयत्नस्य अन्यदपि उदाहरणं भवद्भिः सह संविभाजयितुम् इच्छामि। भवन्तः जानन्ति एव यत् गिरिषु अथ च समतलक्षेत्रेषु वनानि भवन्ति। एतानि वनानि वस्तुतः मृत्तिकां बध्नन्ति धारयन्ति वा। एवमेव समुद्रतटवर्ति क्षेत्रेषु मैंग्रोव इत्याख्यपादपानां महत्त्वं भवति। लवणयुक्तस्य समुद्रस्य जले आर्द्रभूमौ च मैंग्रोव पादपाः उत्पद्यन्ते। समुद्रगत पारिस्थितिकी तन्त्रस्य महत्वपूर्णभागत्वेन च कीर्त्यन्ते। एते मैंग्रोव पादपाः सुनामी चक्रवाताद्यापदाशु तटार्थमतीव सहायकाः सिद्ध्यन्ति। सखायः गुजरात राज्यस्य वन विभागेन एतेषां मैंग्रोव इत्याख्य पादपानां महत्त्वं ज्ञात्वा विशेषाभियानं प्रारब्धमस्ति। 5 वर्षेभ्यः पूर्वम् अहमदाबाद नगरस्य समीपे धोलेरा क्षेत्रे वन विभागस्य दलानि मैंग्रोव इत्याख्य पादपानां रोपणम् आरब्धवन्तः। अद्यत्वे च धोलेरा तटे 350 हेक्टेयर परिमिते क्षेत्रे मैंग्रोव इत्याख्य पादपाः प्रसृताः सन्ति। साम्प्रतमेतेषां मैंग्रोव पादपानां प्रभावः सम्पूर्णे क्षेत्रे दृश्यमानमस्ति। तत्रत्ये पारिस्थितिकी तन्त्रे डॉल्फिन्स् इत्याख्य मत्स्यानां संख्या वर्धितास्ति। कर्कटादि जलजीवानामपि संख्या पूर्वापेक्षया प्रवृद्धा अभवत्। एतदेव न, अधुना तु प्रवासी पक्षिणः अपि प्रभूतसंख्यायामत्र आगच्छन्ति। एतेन न केवलं तत्रत्य पर्यावरणे समीचीनः प्रभावः समक्षमायातः अपि तु धोलेरा क्षेत्रस्य मत्स्यजीविभ्यः अपि लाभः जायमानः अस्ति। सखायः धोलेरा क्षेत्रमतिरिच्य गुजरात राज्यस्य कच्छ नगरे अपि मैंग्रोव इत्याख्य पादपानां रोपणं पूर्णवेगेन प्रचलति। तत्र कोरी क्रीक क्षेत्रे मैंग्रोव लर्निंग सेंटर इत्यस्य नाम मैंग्रोव शिक्षण केन्द्रस्यापि स्थापना जाता अस्ति। सखायः एष एव वनस्पतीनां वृक्षाणां वा गुणविशेषः। स्थानं नाम किमपि भवतु, ते एकैकस्य अपि जीवस्य कल्याणार्थं स्वयोगं प्रयच्छन्ति। अतएव तु अस्माकं शास्त्रेषु उक्तं धन्या महीरुहा येभ्यो निराशां यान्ति नार्थिनः। अर्थात् ते वृक्षाः वनस्पतयश्च धन्याः ये कस्मैचिदपि नैराश्यं न ददति। यस्मिन् क्षेत्रे वयं निवसामः तस्मिन्नेव क्षेत्रे अवश्यमस्माभिः पादपाः रोपणीयाः। अस्माभिः एकः वृक्षः मातुः नाम्ना इत्येतत् अभियानम् इतोपि अग्रे सारणीयम्। मम प्रियाः देशवासिनः, अपि भवन्तः जानन्ति यत् मन की बात इत्यत्र वयं यान् विषयानाश्रित्य चर्चां कुर्मः तेषु मदर्थं किं सर्वतः सन्तुष्टिप्रदः भवति? अहं तु एतस्मिन् विषये वदिष्यामि यत् मन की बात इत्यत्र वयं येषु विषयेषु चर्चां कुर्मः तेभ्यः जनाः समाजाय किमपि उत्तमं किमपि नवीनं च कर्तुं प्रेरिताः भवन्ति। अनेन अस्माकं संस्कृतेः अस्माकं देशस्य च बहवः पक्षाः समक्षम् आगच्छन्ति इति। सखायः भवत्सु बहवः स्मरेयुः यत् प्रायः 5 वर्षेभ्यः पूर्वं मया एतस्मिन्नेव कार्यक्रमे श्वान इति भारत जातीय श्वानानां चर्चा कृता आसीत्। अहं देशवासिनः समेत्य अस्मत् सुरक्षाबलानि अपि निवेदितवान् यत् भारत जातीय श्वानाः सर्वैः दत्तकत्वेन ग्राह्याः इति। यतः ते अस्माकं पर्यावरणस्य परिस्थितेश्च सापेक्षम् आधिक्येन अनुकूलतां प्राप्नुवन्ति। अहमेतद् विज्ञापयन् अत्यन्तं प्रसन्नः यत् एतस्यां दिशि अस्माकं सुरक्षा संस्थाः श्लाघनीय प्रयत्नान् विहितवन्तः इति। सीमा सुरक्षा बलेन केन्द्रीयारक्षितारक्षिबलेन च स्वस्वदलेषु भारत जातीय श्वानानां संख्या वर्धिता अस्ति। श्वानानां प्रशिक्षणार्थं BSF इत्यस्य नाम सीमा सुरक्षा बलस्य राष्ट्रीय प्रशिक्षण केन्द्रं
ग्वालियर जनपदस्य टेकनपुर क्षेत्रे स्थितमस्ति। अत्र उत्तरप्रदेशस्य रामपुर हाउंड इत्यस्मिन्, कर्णाटकस्य, महाराष्ट्रस्य च मुधोल हाउंड इत्यस्मिन् च विशिष्य अवधानं दीयमानमस्ति। एतस्मिन् केन्द्रे प्रशिक्षकाणां प्रविधेः नवाचारस्य च साहाय्येन श्वानाः उत्तमरीत्या प्रशिक्षणं प्राप्नुवन्तः सन्ति। भारत जातीय श्वानानां प्रशिक्षण पुस्तिकाः पुनः लिखिताः सन्ति, येन तेषां विशिष्टबलं बहिः आनेतुं शक्येत। बेंगलुरु नगरस्य CRPF इत्यस्य नाम केन्द्रीयारक्षितारक्षिबलस्य श्वान प्रजनन प्रशिक्षण विद्यालये मोंग्रेल्स, मुधोल हाउंड, कोम्बाई, पांडिकोना इत्येवं विधानां भारतीय श्वानेभ्यः प्रशिक्षणं दीयमानमस्ति। सखायः गतवर्षे लखनऊ नगरे अखिल भारतीय आरक्षिबल कर्तव्य मेलनस्य आयोजन जातमासीत्। तस्मिन् समये रिया इत्याख्यया श्वानया जनानां ध्यानमाकृष्टमासीत्। सा सीमा सुरक्षा बलेन प्रशिक्षिता मुधोल हाउंड इत्याख्य वर्गीया अस्ति। रिया इत्येषा अनेक वैदेशिक जातीय श्वानान् पराजित्य तत्र प्रथम पुरस्कारं प्राप्तवती। सखायः अधुना सीमा सुरक्षा बलेन श्वानेभ्यः वैदेशिक नाम्नां स्थाने भारतीय नामानि प्रदातुं नव परम्परा आरब्धास्ति। अस्माकं देशस्तरीय श्वानैः तु अद्भुत साहसस्य प्रदर्शनं कारितमस्ति। गतवर्षे छत्तीसगढ़ राज्यस्य माओवाद दुष्प्रभावित क्षेत्रे निरीक्षण परस्य केन्द्रीयारक्षितारक्षिबलस्य एकः देशीयः श्वानः 8 किलोग्राम भारयुतं विस्फोटकम् अभिज्ञातवान्। एतस्यां दिशि सीमा सुरक्षा बलेन केन्द्रीयारक्षितारक्षिबलेन च ये प्रयासाः विहिताः तानालक्ष्य अहम् एतयोः विशेषबलयोः अभिनन्दनं करोमि। वस्तुतस्तु अहम् अक्टोबर मासस्य 31 दिनाङ्कमपि प्रतीक्षे। लौहपुरुषस्य सरदार पटेल वर्यस्य जन्म जयन्ती दिवसः एषः। एतस्मिन् अवसरे गुजरात राज्यस्य एकता नगरे स्टैच्यू ऑफ यूनिटी इत्यस्य नाम एकता प्रतिमायाः समीपे प्रतिवर्षं विशेष कार्यक्रमाणाम् आयोजनं भवति। अत्र एकता दिवस संबद्धं पथसञ्चलनमपि भवति। अथ च पथसञ्चलने भारतीय श्वानानां बलं पुनश्च प्रदर्शितं भविष्यति। भवन्तः अपि समयं निष्कास्य एतद् अवश्यं पश्यन्तु। मम प्रियाः देशवासिनः, सरदार पटेल वर्यस्य सार्धैकशततम जयन्त्याः दिनं समग्र देशार्थं विशेषावसरत्वेन अस्ति। सरदार पटेलः आधुनिककालगतासु राष्ट्रस्य महाविभूतिषु अन्यतमः अस्ति। तस्य विशिष्टे व्यक्तित्वे अनेके गुणाः युगपद अवर्तन्त। सः अत्यन्तं प्रतिभाशाली छात्रः आसीत्। भारत ब्रिटेन देशयोः अध्ययनकाले उभयत्र असौ उत्कृष्टं प्रदर्शनमकरोत्। स्वकार्यकाले सः सफलेषु अधिवक्तृषु अन्यतमः आसीत्। न्यायालय प्रणाल्यां सः इतोपि प्रतिष्ठां समर्जितुं समर्थः आसीत्। परं गान्धीवर्येण प्रेरितः सन् असौ आत्मानं स्वतन्त्रतान्दोलने सर्वथा समर्पयत्। खेडा सत्याग्रहतः बोरसद सत्याग्रहं यावत् अनेकेषु आन्दोलनेषु तदीयं योगदानम् अधुनापि स्मर्यते। अहमदाबाद नगर निगमस्य प्रमुखत्वेन अपि तदीयः कार्यकालः ऐतिहासिकः आसीत्। स्वच्छता सुशासनाभ्यां तदीया प्राथमिकता आसीत्। उपप्रधानमन्त्री रूपेण अथ च गृहमन्त्री रूपेण तदीय योगदानार्थं वयं सर्वदैव तस्य आधमर्ण्यं भजिष्यामः। सखायः सरदार पटेल वर्येण भारतस्य ब्यूरोक्रेटिक फ्रेमवर्क अर्थात प्राशासनिकाधिकारी संरचनायाः दृढा आधारशिला संस्थापिता। देशस्य एकतायै अखण्डतायै च असौ अद्वितीय प्रयासान् अकरोत्। मम आग्रहः भवतः सर्वान् प्रति अस्ति। अक्टोबर मासस्य 31 दिनाङ्के सरदार साहब वर्यस्य जयन्त्यां देशे आयोक्ष्यमाणे रन फॉर यूनिटी इत्येतस्मिन् धावनोपक्रमे भवन्तः अवश्यं सम्मिलिताः भवन्तु। न तु एकाकिनः अपि तु सर्वान् स्वीकृत्य सम्मिलिताः भवन्तु भवन्तः। प्रकारान्तरेण युवचेतनायाः अवसरभूतः एषः एकता धावनक्रमः जायेत। अनेन एकता दृढतरा भवेत्। एषा एव तादृशं महाजनं प्रति अस्मदीया वास्तविक श्रद्धाञ्जलिः भवति, येन भारतम् एकता सूत्रे आसीत् संयोजितम्। मम प्रियाः देशवासिनः,
चायपेयेन सह मम सम्बद्धतां तु भवन्तः सर्वे अपि जानन्ति एव। परमहं चिन्तितवान् यत् मन की बात इत्येतस्मिन् कार्यक्रमे किमर्थं कॉफी पेये चर्चा न स्यात्। भवन्तः स्मरन्तः स्युः विगत वर्षे मन की बात इत्येतस्मिन् कार्यक्रमे वयम् अराकू कॉफी विषये वार्तां कृतवन्तः। नातिचिरमेव ओडिशा राज्यस्य अनेके जनाः कोरापुट कॉफी पेयमालक्ष्य अपि स्वीयाः भावनाः प्रकटितवन्तः। ते पत्रं विलिख्य मां न्यवेदयन् यत् मन की बात इत्येतस्मिन् कार्यक्रमे कोरापुट कॉफी विषयिणी अपि चर्चा भवतु। सखायः, अहं सूचितः अस्मि यत् कोरापुट कॉफी पेयस्य स्वादः उत्कृष्टः भवति। न एतावानेव, उत्कृष्टेन स्वादेन सह कॉफी कृषिः अपि जनेभ्यः अत्यन्तं लाभं प्रददाति। कोरापुट इत्यत्र केचन जनाः तादृशाः अपि सन्ति ये उत्साहवन्तः सन्तः कॉफी कृषिं कुर्वन्तः सन्ति। कॉर्पोरेट इत्येतस्मिन् जगति उत्तमां वृत्तिं कुर्वन्तः आसन्, परं तेषां रुचिः कॉफी पेये अधिका आसीत्। ते च एतस्मिन्नेव क्षेत्रमागत्य सफलतया च कार्यं कुर्वन्तः सन्ति। एतादृश्यः अनेकाः महिलाः अपि सन्ति यासां जीवने कॉफी इत्यनेन सुखदं परिवर्तनमागतम्। कॉफी द्वारा ताः सम्माननं समृद्धिं च आप्तवत्यः। सत्यमेव उक्तमस्ति, कोरापुट कॉफी पेयम् अत्यन्तं सुस्वादुः, इदम् ओडिशायाः गौरवमिति। सखायः, विश्वस्मिन् विश्वे भारतस्य कॉफी इति पेयम् अत्यन्तं लोकप्रियं जायमानमस्ति। कर्णाटक राज्यस्य चिकमंगलुरु, कुर्ग, हासन इत्येतानि क्षेत्राणि भवेयुः, उत तमिलनाडु राज्यस्य पुलनी, शेवरॉय, नीलगिरि, अन्नामलाई इत्येतानि क्षेत्राणि। कर्णाटक तमिलनाडु राज्ययोः सीमायां बिलिगिरि क्षेत्रं भवेत्, प्रत्युत केरल राज्यस्य वायनाड, ट्रावणकोर, मालाबार इत्येतानि क्षेत्राणि। भारतस्य कॉफी पेयस्य वैविध्यं दर्शनयोग्यमस्ति। अहं ज्ञापितः अस्मि यत् अस्माकं पूर्वोत्तर क्षेत्रमपि कॉफी कृषिक्षेत्रे वर्धमानमस्ति। अनेन भारतीय कॉफी पेयस्य अभिज्ञानं विश्वस्मिन्नपि विश्वे दृढतरं जायमानमस्ति। अतएव कॉफी इत्येतस्मिन् पेयपदार्थे येषां रुचिः अस्ति ते कथयन्ति भारतस्य कॉफी पेयं सर्वोत्तममस्ति। भारते निर्मितम् एतत् पेयं विश्वस्मिन्नपि विश्वे रुचियुतं जायते। मम प्रियाः देशवासिनः, अधुना मन की बात इत्येतस्मिन् कार्यक्रमे एतादृशस्य विषयस्य चर्चा अस्ति यः अस्माकं सर्वेषां हृदयस्थः विद्यते। एष विषयः अस्ति अस्माकं राष्ट्रियगीतसम्बद्धः। भारतस्य राष्ट्रगीतम् अर्थात् वन्दे मातरम् इत्येतत्। तादृशमेतत् गीतं यस्य प्रथमः शब्दः एव अस्माकं हृदये भावनावेगं समानयति। वन्दे मातरम् इत्येतस्मिन् कथने कियन्तो भावाः, कियन्त ऊर्जाः सन्ति। सहजाभिप्रायः एषः यदस्मान् पराम्बायाः भारत्याः वात्सल्यस्य अनुभवं कारयति। एतदेव गीतं परम्बायाः भारत्याः सन्ततिभूतान् अस्मान् स्वदायित्वबोधं कारयति। यदि कठिन समयः भवति तर्हि वन्दे मातरम् इत्येषः उद्घोषः 40 कोटि संख्याकेषु भारतीयेषु एकताभावपराम् ऊर्जां पूरयति। सखायः, राष्ट्रभक्तिः पराम्बा भारत्या सह प्रेम इत्येषा हि यदि शब्दैः अनभिव्यक्ता भावना अस्ति तर्हि वन्दे मातरम् इत्येतत् तस्यै अमूर्त भावनायै साकार स्वर प्रदात्री गीतम्। एतस्य रचना बंकीमचन्द्र चट्टोपाध्याय वर्येण आबहोः कालात् परतन्त्र भावेन शिथिले कृते भारते नूतन प्राण संचारार्थं कृता। भवतु नाम वन्दे मातरम् इति गीतम् ऊनविंश शताब्दे लिखितम्, परम् एतस्य भावना भारतस्य सहस्राधिक वर्ष प्राचीनया अमर चेतनया सम्बद्धा आसीत्। माता भूमिः पुत्रोऽहं पृथिव्याः इत्येतेन यः भावः वेदैः समुपस्थाप्य भारतीय सभ्यतायाः आधारशिला स्थापिता आसीत्, बंकिमचन्द्रवर्येण सह एव वन्दे मातरम् इति गीतं विलिख्य मातृभूमेः तत्सन्ततीनां च सम्बन्धः भावविश्वे मन्त्ररूपेण सुगुम्फितः आसीत्। सखायः,
भवन्तः चिन्तयन्तः स्युः यत् सहसा अहं किमर्थं वन्दे मातरम् इत्यस्य अधिकचर्चां कुर्वन्नस्मि। वस्तुतः कतिपयदिनानाम् अनन्तरं नवेम्बर् मासस्य 7 दिनाङ्के वयं वन्दे मातरम् इति गीतस्य सार्धैकशततमे वर्षोत्सवे प्रवेशं करिष्यामः। सार्धैकशतवर्षेभ्यः पूर्वं वन्दे मातरम् इत्यस्य रचना जाता, अथ 96-अष्टादशशततमे वर्षे गुरुदेव रवीन्द्रनाथ टैगोर वर्येण प्रथमवारं गीतम् आसीत् एतत्। सखायः वन्दे मातरम् इत्येतस्य गानेन कोटिशः देशवासिभिः सर्वदा राष्ट्रप्रेम्णः अपारोत्साहः अनुभूतः अस्ति। अस्माकं सन्ततयः वन्दे मातरम् इति गीतस्य शब्दैः भारतस्य जीवतः भव्यरूपस्य च दर्शनं कृतवन्तः। सुजलां सुफलां मलयज शीतलां शस्यश्यामलां मातरं वन्दे मातरम्। एतादृशमेव भारतम् अस्माभिः रचनीयम्। वन्दे मातरम् इति गीतमस्माकम् एतादृशैः प्रयासैः सर्वदा अस्माकं प्रेरणारूपं भवेत्। अतएव वयं वन्दे मातरम् इत्येतस्य सार्धैकशततमवर्षमपि चिरस्मरणीयं करवाम। आगामि सन्ततिभ्यः एषा संस्कारसरित् अस्माभिः अग्रे वर्धनीया। आगामिने काले वन्दे मातरम् इत्यनेन सम्बद्धाः अनेके कार्यक्रमाः भवेयुः। देशे विविधानि आयोजनानि भवेयुः। अहमिच्छामि वयं सर्वे देशवासिनः वन्दे मातरम् इत्येतस्य गौरवगानार्थं स्वतः स्फूर्तभावनाभिः अपि प्रयासं कुर्याम। भवन्तः स्वपरामर्शान् वन्दे मातरम् सार्धैकशतम् इत्येतत् उपयुज्य अवश्यं मह्यं प्रेषयन्तु। वन्दे मातरम् सार्धैकशतम् इति। अहं भवतः परामर्शानां प्रतीक्षां करिष्यामि। वयं सर्वे च एतम् अवसरम् ऐतिहासिकं कर्तुं कार्यं करिष्यामः। मम प्रियाः देशवासिनः, संस्कृतस्य नाम श्रुत्वा एव अस्माकं मनः मस्तिष्कयोः आयान्ति आस्माकीनाः धर्मग्रन्थाः, वेदाः, उपनिषदः, पुराणानि, शास्त्राणि, प्राचीनं ज्ञानविज्ञानम्, अध्यात्मदर्शनं च। परं कदाचित् एतैः सर्वैः सह संस्कृतं व्यवहारभाषा अपि आसीत्। तस्मिन् युगे अध्ययनं शोधाश्च संस्कृतभाषायामेव क्रियन्ते स्म। नाट्यमञ्चनमपि संस्कृतेन भवति स्म। परं दौर्भाग्येन परतन्त्रता काले अथ स्वातन्त्र्योत्तरमपि संस्कृतं सततम् उपेक्षाभावं सम्मुखीकृतवत्। एतेन कारणेन युवसन्ततिषु संस्कृतं प्रति आकर्षणमपि क्रमेण न्यूनतां गतम्। परं सखायः अधुना समयः परिवर्त्यमानः अस्ति। तस्मात् संस्कृतस्य समयः अपि परिवर्तते। संस्कृत्या अथ च जनसञ्चारमाध्यमगतेन विश्वेन संस्कृतार्थं नूतनः प्राणवायुः प्रदत्तः अस्ति। एषु दिनेषु अनेके युवानः संस्कृतमालक्ष्य विविधानि रुचिकरकार्याणि कुर्वन्ति। भवन्तः जनसञ्चारमाध्यमेषु तादृशानि अनेकानि रील्स् इति संक्षिप्तानि चलच्चित्राणि द्रक्ष्यन्ति, यत्र अनेके युवानः संस्कृतेन संस्कृतविषये च वार्तां कुर्वन्तः दृश्यन्ते। अनेके जनास्तु जनसञ्चारमाध्यमगतया स्वीयलेखया संस्कृतपाठनमपि कुर्वन्ति। एतादृशः एव एकः युवा कॉन्टेंट क्रिएटर इति अस्ति। भाई यश सालुंके इत्यसौ। यशसः वैशिष्ट्यम् एतत् यत् असौ दृश्य सामग्री निर्माता अपि अस्ति, अथ क्रिकेट क्रीडकः अपि अस्ति। क्रिकेट क्रीडाक्रमे संस्कृतेन भाषमानस्य तस्य संक्षिप्त चलचित्रं जनैः अत्यन्तं पुरस्कृतं। शृण्वन्तु भवन्तः। पश्यतु अहं कथं क्रीडामि। देवराज सेव्यमान पावनाङ्घ्रिपङ्कजं ज्ञानयज्ञसूत्रमिन्दुशेखरं कृपाकरम्। प्रातः नूतनं कन्दुकं गृह्णातु। नारदादियोगिवृन्दवन्दितं दिगम्बरम्। इमं कन्दुकं सावधानेन पश्य चषटकाय ताडय। आशिकापुराधिनाथ कालभैरवं भजे, कालभैरवं भजे। सखायः कमला अथ जाह्नवी इत्यनयोः भगिन्योः कार्यमपि उत्कृष्टमस्ति। एते भगिन्यौ अध्यात्मदर्शनसङ्गीताधृतां प्रदर्शनसामग्रीः निर्मान्ति।
इंस्टाग्राम इत्येतस्मिन् पटले इतोपि एकस्य युवकस्य लेखा अस्ति संस्कृत छात्रोऽहम् इत्याख्या। एतस्याः लेखायाः सञ्चालकाः युवसहयोगिनः संस्कृतसम्बद्धाः सूचनाः प्रकाशयन्ति। ते संस्कृतेन परिहासपराणि चलच्चित्राणि अपि निर्मान्ति। युवजनाः संस्कृतभाषायां निर्मितानि एतानि चलच्चित्राणि अतिमात्रं प्रशंसन्ति। भवत्सु बहवः सहयोगिनः समष्ट्याः चलच्चित्राणि अपि दृष्टवन्तः स्युः। समष्टिः गीतानि संस्कृतभाषायां विभिन्नरीत्या प्रस्तौति। एकः इतोपि युवा अस्ति भावेश भीमनाथनी इत्यसौ। भावेशः संस्कृतश्लोकानाम् आध्यात्मिकदर्शनस्य विविधसिद्धान्तानां च चर्चां करोति। सखायः भाषा कस्यापि सभ्यतायाः मूल्यानां परम्पराणां च वाहिका भवति। एष कर्तव्यभारः संस्कृतभाषया सहस्रेभ्यः वर्षेभ्यः सम्पादितः। इदं सुखदं वर्तते यत् संस्कृताय अपि केचन युवानः स्वकर्तव्यं परिपालयन्ति। मम प्रियाः देशवासिनः, अधुना भवतः फ्लैशबैक इति स्वप्नदृश्ये नेष्यामि। कल्प्यतां भवन्तः 20तमशताब्द्याः आदिकालः। तदा न कुत्रापि स्वातन्त्र्यस्य काचिदपि आशा दृश्यते स्म। अशेषे हि भारतवर्षे आङ्ग्लैः शोषणस्य सर्वाः मर्यादाः अतिक्रान्ताः आसन्। तस्मिन् काले हैदराबाद नगरस्य राष्ट्रभक्तजनानां प्रति तु दमनकालः अत्यन्तं निर्घृणः आसीत्। ते क्रूरस्य संवेदनविरहितस्य च निजामस्य अत्याचारान् सोढुं बाध्याः आसन्। दरिद्रेषु वञ्चितेषु आदिवासी जनसमूहेषु च अत्याचारस्य न कापि मर्यादा आसीत्। तेषां भूमयोपह्रियन्ते स्म, अदेयं च करारोपणं क्रियन्ते स्म। यदि ते न्यायस्य अस्य प्रतीकारं कुर्वन्ति स्म तर्हि तेषां हस्तानि अपि विच्छिद्यन्ते स्म। सखायः, एतादृशे दुर्दिनकाले एकः 20-वर्षदेशीयः युवकः अन्यायस्य विरुद्धे स्थितः आसीत्। सविशेषमद्य अहं तस्य यूनः चर्चां करोमि। नामोक्तेः पूर्वं तस्य वीर्यं कथयामि। सखायः, तदानीन्तने काले निजामस्य विरुद्धे एकमपि वाक्यम् अपराधः मन्यते स्म। तेन यूना सिद्दिकी इत्याख्यं निजामस्य एकम् अधिकारिणं प्रत्यक्षं समाह्वानं कृतमासीत्। निजामेन सिद्दिकी कृषकाणां शस्यानां बलाद्ग्रहणाय प्रेषितः, किन्तु अत्याचारस्य विरुद्धे तस्मिन् संघर्षे तेन यूना सिद्दिकी व्यापादितः। स च निग्रहणात् अपि पलायने सफलो जातः। निजामस्य अत्याचारी रक्षकेभ्यः परित्राणाय सः शतशः योजनानि दूरं गत्वा असमप्रदेशं प्राप्तवान्। सखायः, यं महान्तं व्यक्तित्वं चर्चयामि तस्य नामास्ति कोमरं भीमः। अधुनैव अक्टोबर् मासस्य 22 तिथौ तस्य जन्म जयन्ती सम्मानिता अस्ति। कोमराम भीमस्य आयुः दीर्घा नासीत्। 40 वर्षपर्यन्तं तस्य जीवनमासीत्। तथापि स्वजीवनेन तेन असंख्येषु जनेषु, विशेषतः आदिवासी समाजस्य हृदयेषु अविलोप्यं चिह्नं निवेशितम्। निजामस्य विरुद्धे संघर्षशील जनानां मध्ये सः नूतनां शक्तिं सञ्चारितवान्। सः स्वरणनीतिक कौशल विशेषेण प्रथितः आसीत्। निजाम राज्यस्य कृते सः महत् समाह्वानम् अभवत्। 40-19-तमे वर्षे निजामस्य पुरुषैः सह हतः। यूनः प्रति मम निवेदनं यत् ते तस्मिन् विषये इतोप्यधिकं ज्ञातुं प्रयत्नं कुर्वन्तु। कोमरं भीमस्य कृते मम विनम्र श्रद्धाञ्जलिः। तस्य स्मृतिः सदा जनानां हृदयेषु स्थास्यति इति। सखायः, आगामिनि मासे 15 दिने जनजातीय गौरव दिवसः समाचरिष्यते। एष भगवान् बिरसा मुण्डा महाभागस्य जयन्त्याः शुभावसरः। अहं भगवन्तं बिरसा मुण्डा महाभागं सश्रद्धं प्रणमामि। राष्ट्रस्य स्वातन्त्र्याय, आदिवासी जनाधिकाराय च तेन यः यत्नः कृतः सः अतुलनीयः। इदं मदीयं सौभाग्यं यत् मया झारखण्ड प्रदेशे बिरसा मुण्डा महाभागस्य उलिहातु ग्रामं गन्तुम् अवसरः प्राप्तः। तत्रस्थां मृत्तिकां शिरसि स्थाप्य प्रणम्य चाभिवादितवान् अस्मि। भगवान् बिरसा मुण्डा, कोमरं भीम सदृशाः एव अस्माकम् आदिवासी जनसमूहेषु अन्याः अपि बह्व्यः विभूतयः अभवन्। मम प्रार्थनेयं यत् भवन्तः तेषां विषये अवश्यमेव पठेयुः। मम प्रियाः देशवासिनः,
मन की बात इत्यस्य कार्यक्रमाय मया भवद्भिः प्रेषिताः बहवः सन्देशाः लभ्यन्ते। केचन तेषु सन्देशेषु स्वप्रदेशीयानां प्रतिभावतां व्यक्तित्वानां विषये अपि वर्णयन्ति। तत् पठित्वा मम मनः प्रीत्या पूर्यते। अस्माकं लघ्वीषु पुरीषु नगरेषु ग्रामेषु च अभिनव विचाराः आरभ्यन्ते। यदि भवन्तः तादृशान् व्यक्तीन् समूहान् वा जानन्ति ये सेवाभावेन समाज परिवर्तनं साधयन्ति तर्हि तद्विषयं मां ज्ञापयन्तु। मम प्रतीक्षा भवन्तः प्रेषयन्तु। अहं भवतां सन्देशान् प्रतीक्षे। आगामिनि मासे पुनः वयं मन की बात इत्यस्य अन्यस्मिन् अंके मिलामः नूतन विषयैः सह। तावदहम् आपृच्छां वाञ्छामि। भवन्तः सर्वे धन्यवादार्हाः। नमः सर्वेभ्यः। अभी आप माननीय प्रधानमंत्री श्री नरेंद्र मोदी के मन की बात का संस्कृत अनुवाद सुन रहे थे। ये कार्यक्रम आकाशवाणी के दिल्ली केंद्र से प्रसारित किया गया।